ईक्ष् धातोः कर्तरि लङ्लकारे आत्मनेपदे रूपाणि। ईक्ष धातोः कर्तरि लङ्लकारे आत्मनेपदे रूपाणि। ऐक्षत ऐक्षत ऐक्षेताम् ऐक्षेताम् ऐक्षन्त ऐक्षन्त ऐक्षथाः ऐक्षथाः ऐक्षेथाम् ऐक्षेथाम् ऐक्षध्वम् ऐक्षध्वम् ऐक्षे ऐक्षे ऐक्षावहि ऐक्षावहि ऐक्षामहि ऐक्षामहि ऐक्षत ऐक्षेताम् ऐक्षन्त ऐक्षत ऐक्षेताम् ऐक्षन्त ऐक्षत ऐक्षेताम् ऐक्षन्त ऐक्षथाः ऐक्षेथाम् ऐक्षध्वम् ऐक्षथाः ऐक्षेथाम् ऐक्षध्वम् ऐक्षथाः ऐक्षेथाम् ऐक्षध्वम् ऐक्षे ऐक्षावहि ऐक्षामहि ऐक्षे ऐक्षावहि ऐक्षामहि ऐक्षे ऐक्षावहि ऐक्षामहि ऐक्षत ऐक्षेताम् ऐक्षन्त ऐक्षथाः ऐक्षेथाम् ऐक्षध्वम् ऐक्षत ऐक्षेताम् ऐक्षन्त ऐक्षथाः ऐक्षेथाम् ऐक्षध्वम् ऐक्षत ऐक्षेताम् ऐक्षन्त ऐक्षथाः ऐक्षेथाम् ऐक्षध्वम् ऐक्षे ऐक्षावहि ऐक्षामहि ऐक्षे ऐक्षावहि ऐक्षामहि ऐक्षे ऐक्षावहि ऐक्षामहि ऐक्षत ऐक्षेताम् ऐक्षन्त ऐक्षथाः ऐक्षेथाम् ऐक्षध्वम् ऐक्षे ऐक्षावहि ऐक्षामहि ऐक्षत ऐक्षेताम् ऐक्षन्त ऐक्षथाः ऐक्षेथाम् ऐक्षध्वम् ऐक्षे ऐक्षावहि ऐक्षामहि ऐक्षत ऐक्षेताम् ऐक्षन्त ऐक्षथाः ऐक्षेथाम् ऐक्षध्वम् ऐक्षे ऐक्षावहि ऐक्षामहि